वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रये। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। श्रीगुरुभ्यो नमः। तथा च लिङ्गर्थः कः इति विचारः अस्माभिः पूर्वं कृतः। तत्र इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ठ अननुबन्धित्वम् इति त्रयः अंशाः उक्ताः। तत्र इष्टसाधनत्वमेव प्रवर्तनात्वं तत्रैव लिङ्लकारः भवति इति एषः वैयाकरणानां सिद्धान्तः। तस्मिन् प्रवर्तनात्वे कृतिसाध्यत्वम् इति अंशः अनपेक्षितः। यतोहि कृतिसाध्यत्वम् इति अर्थः अन्येन प्रमाणेन सिद्ध्यति, व्यवहारादिना वा सिद्ध्यति, पुनः अनुमानप्रमाणेन सिद्ध्यति। अतः कृतिसाध्यत्वम् इति अंशः अनपेक्षितः इति ग्रन्थकारेण निराक्रियते। एवमेव बलवदनिष्ठ अननुबन्धित्वम् इति अंशः अपि अनपेक्षितः। तत्र द्वेषाभावः एव तत्र कारणं भवति। बलवदनिष्ठ अननुबन्धित्वं नाम कार्ये विघ्नस्य अभावः स्यात्। यस्मिन् कार्ये मनुष्यस्य प्रवृत्तिर्भवति तत्र विघ्नस्य अभावः स्यात्। तदानीमेव तादृशबुद्धौ सत्यामेव पुरुषः तस्मिन् कर्मणि प्रवृत्तः भवति। अतः बलवदनिष्ठ अननुबन्धित्वम् इति अंशः अपि प्रवृत्तौ कारणम् इति नैयायिकैः कथ्यते। परन्तु सर्वत्रापि कार्ये विघ्नस्य अभावः भवेत् इति यः अंशः सः अंशः सर्वतन्त्रसिद्धः। लोके सः अंशः ज्ञायते। यदि कृतेन तेन कार्येण किमपि अनिष्टं जायते चेत् मनुष्यः तत्र न प्रवर्तत एव। सः कार्यप्रवृत्तेः पूर्वमेव चिन्तयेत्, अनेन कार्येण किमपि विघ्नं भवति वा, बलवत् विघ्नं किमपि जायते वा इति विचिन्त्यैव पुरुषः तस्मिन् कर्मणि प्रवृत्तः भवति। यदि कृतेन तेन कार्येण तत्र बलवत् अनिष्टं जायते इति तस्य ज्ञानम् अस्ति चेत् तर्हि सः तत् कार्यं कर्तुमेव नैव गच्छति। अतः बलवदनिष्ठ अननुबन्धित्वम् इति यत् कारणं तत् लोकत एव सिद्ध्यति। सः विदितविषय एव, नूतनः अंशः न। अतः तादृशम् अंशं वक्तुं लिङ्लकारस्य आवश्यकता नास्त्येव। सः अंशः लोकत एव सिद्ध्यति। यदि तस्मिन् कार्ये बहवः विघ्नाः सन्ति चेत् तत्र द्वेषः उदेति मनुष्यस्य, पुरुषस्य। तद्वशादेव सः तस्मिन् कर्मणि सः नैव प्रवर्तते। अतः एतादृश अंशं वक्तुं लिङ्लकारस्य प्रसक्तिः नास्ति। लिङ्लकारः अनपेक्षितः। परन्तु लिङ्लकारः कुत्र भवति, कस्मिन् अंशे भवति? इदम् अदिष्टसाधनम् इति ज्ञानं यत्र भवति तदेव ज्ञानं, स एव अर्थः लिङ्लकारस्य अर्थः। लिङ् नाम प्रवृत्तिः, प्रवर्तनारूपः अर्थः लिङ्लकारस्य अर्थः। प्रवर्तनानामका इदम् अदिष्टसाधनम् इति ज्ञानम्। इदं कार्यं मम इष्टं जनयति इति ज्ञानं यदि भवति चेत् तत्र प्रवृत्तिः जायते। तादृशप्रवृत्तौ लिङ्लकारस्य प्रसक्तिः भवति। अतः इष्टसाधनत्वमेव लिङ्लकारस्य अर्थः इति एषः सिद्धान्तः। तत्र किञ्चित् वाक्यम् अस्माभिः न दृष्टमासीत्, तद् कथ्यते। तत्र आस्तिककामुकस्य नरकसाधनता ज्ञानदशायाम् उत्कटेच्छया द्वेषाभावदशायां प्रवृत्तेः व्यभिचारात् च। तत्र नैयायिकैः उक्तं बलवत् अनिष्ट अननुबन्धित्वम् अपि स्यात्। इदं कार्यं मम विघ्नं किमपि न जनयेत् इति ज्ञाने सत्येव पुरुषः तस्मिन् कर्मणि प्रवृत्तः भवति। अतः बलवदनिष्ठ अननुबन्धित्वम् इति अंशः अपि योजनीयः इति नैयायिकैः
उक्तम्। परन्तु सर्वत्र अस्य अंशस्य समन्वयः कर्तुं न शक्यते। कुतः न शक्यते? इदं कार्यं मम अनिष्टम् अति अनिष्टं जनयति इति बुद्धौ सत्यपि पुरुषः क्वचित् प्रवर्तते। लोके तथा अस्माभिः दृष्टमस्ति। कुत्र दृष्टम् इति चेत् आस्तिककामुकः इति कथ्यते ग्रन्थकारे। आस्तिककामुकः नाम कश्चित् पुरुषः धर्मं जानाति अधर्ममपि जानाति, किं कार्यं कर्तव्यम् इति जानाति, किं कार्यं न कर्तव्यम् इत्यपि जानाति। सत्कर्मकरणेन किं लभ्यते, मोक्षादिकं लभ्यते इत्यपि ज्ञानं तस्य पुरुषस्य अस्ति। असत्कर्मकरणेन अधर्मप्राप्तिरपि भवति इति ज्ञानम् अपि तस्य पुरुषस्य अस्ति। तादृशः आस्तिककामुकः कदाचित् उत्कटेच्छया असत्कर्मसु प्रवृत्तः भवति। कुत्र कीदृश असत्कर्मसु इति चेत् वेश्यायां स्त्रियां तस्य प्रवृत्तिः जायते। वेश्यस्त्रियां सः प्रवृत्तः भवति। सः जानाति, सः आस्तिककामुकः, सः धर्ममपि जानाति अधर्ममपि जानाति। यदि मया ईदृशं कार्यं क्रियते चेत् मम अवश्यं नरकगमनं भवत्येव इति ज्ञानं तस्य अस्ति। अनेन कार्येण मम अनिष्टं बहु इदं कार्यं मम अनिष्टं जनयति इति ज्ञानम् अस्ति चेदपि उत्कट इच्छया तस्मिन् कर्मणि सः प्रवृत्तः भवति। अतः बलवदनिष्ठ अननुबन्धित्वं कार्यप्रवृत्तौ कारणम् इति वक्तुं न शक्यते। अत्र अनिष्टस्य ज्ञाने सत्यपि पुरुषः तस्मिन् कार्ये प्रवृत्तः भवति। अतः एषः अंशः प्रवृत्तौ कारणम् इति वक्तुमेव न शक्यते। अत्र तत् कारणं व्यभिचरितं तदेव सः कथयति ग्रन्थकारः। आस्तिककामुकस्य नरकसाधनता ज्ञानदशायां सः जानाति। आस्तिककामुकः सः धर्मः कः अधर्मः कः इति अंशे सः महान् विचारं कृतवान्। सः सर्वं जानाति। अथापि सः तथा न चिन्तयति, यदि वेश्यस्त्रियां गमनं करोमि चेत् मम नरकसाधनम् अवश्यं भविष्यति, नरकगमनम् अवश्यं भविष्यति इति ज्ञानसत्त्वेपि उत्कटेच्छया द्वेषाभावदशायां प्रवृत्तेः व्यभिचाराच्च। परन्तु तादृशज्ञानम् अस्ति चेदपि उत्कटया कामवासनया धार्मिकः मनुष्यः नरकसाधनरूपे वेश्यगमनकर्मणि प्रवृत्तः भवति। अत्र तस्य ज्ञानं नास्ति वा? इदं मम अनिष्टं जनयति इति ज्ञानं तस्य नास्ति वा? अस्ति तस्य। अथापि सः तत्र प्रवृत्तः भवति। तर्हि इष्टसाधनता ज्ञानं सर्वत्र कारणम् इति वक्तुं शक्यते वा? न शक्यते। तत् कारणम् एतादृशस्थले व्यभिचरितम् इत्यतः तत् प्रवृत्तौ कारणम् अनिष्टसाधनं बलवदनिष्ट अननुबन्धित्वं कारणम् इति वक्तुं न शक्यते। यतोहि तादृशज्ञानसत्त्वेपि पुरुषस्य कदाचित् कर्मसु प्रवृत्तिः दृष्टः, लोके दृष्टः। अतः सर्वदा अस्माभिः इष्टसाधनमेव प्रवृत्तौ कारणम् इति अस्माभिः स्वीकर्तव्यं। सः एक एव अंशः स्वीकर्तव्यः। न वा कृतिसाध्यत्वम् इति अंशः, न वा बलवदनिष्ठ अननुबन्धित्वम् इति अंशः, किन्तु इष्टसाधनत्वमेव प्रवृत्तौ कारणम्। अतः इष्टसाधनत्वमेव प्रवर्तनात्मम्। तादृशप्रवर्तनारूपे अर्थे लिङ्लकारः भवति। एषः अंशः मण्डनमिश्रैः अपि स्पष्टीकृतः। पुंसां नेष्टाभ्युपायत्वात् क्रियासु अन्यः प्रवर्तकः प्रवृत्तिहेतुं धर्मं च प्रवदन्ति प्रवर्तनाम् इति कथयद्भिः
मण्डनमिश्रैः अपि एष एव अंशः स्पष्टीकृतः। सर्वेषामपि पुरुषाणां कर्मसु प्रवृत्तौ एकमात्रं कारणं भवति इष्टसाधनता ज्ञानम्। केवलं तदेकमेव कारणं। तदेव प्रवृत्तिहेतुः। स एव प्रवृत्तिहेतुः। प्रवृत्तिहेतुं धर्मं च प्रवदन्ति प्रवर्तनाम्। इष्टसाधनता ज्ञानं विना अन्यत् कारणं प्रवृत्तौ नास्ति। अतः इष्टसाधनत्वमेव प्रवर्तनात्वं। तत्रैव लिङ्लकारः भवति इति न केवलं वैयाकरणानामेव अभिप्रायः अपि तु मीमांसकाः अपि अत्र अस्माकम् अनुकूलाः एव। तेपि अस्माकं मतम् उररीकुर्वन्ति। अतः इष्टसाधनत्वमेव प्रवर्तनात्वं। प्रवर्तनायां लिङ्लकारः इति अत्र सिद्धान्तः। इति लिङ्लकारस्य विषयः। लिङ्लकारस्य सूत्रकारमतरीत्यार्थः। पुनः प्रवर्तनात्वं नाम किम् इति लक्षणम्। अत्रार्थे नैयायिकानां मतं, तेषां खण्डनं, पुनः मीमांसकानां सम्मतिः इति एते अंशाः अत्र चर्चिताः। ततश्च प्रपञ्चितं चैतत् वैयाकरणभूषणे। अयं ग्रन्थः भूषणसारः। इतोपि यदि अधिकजिज्ञासा अस्ति चेत् अस्माभिः नाम कौण्डभट्टेन बृहद्भूषणम् इति कश्चन ग्रन्थः विलिखितः। तत्र इतोपि विस्तारेण एते अंशाः चर्चिताः। यदि भवतां जिज्ञासा अस्ति चेत् तं ग्रन्थं द्रष्टुमर्हन्ति इति कथयति ग्रन्थकारः, न अहम्। इत्थञ्च प्रपञ्चितं च एतत् वैयाकरणभूषणे बृहद्भूषणे ग्रन्थे इतोपि स्पष्टतया एते अंशाः निरूपिताः सन्ति। ततश्च प्रेरणादौ इत्यत्र आदिना हेतुहेतुमतोर्लिङ् आशिषि लिङ् लोटौ इति सूत्रोक्ताः हेतुहेतुमद्भावादयः गृह्यन्ते। इत्थञ्च प्रवर्तनायां लिङ् इति एतावत् पर्यन्तम् उपपादितम्। तत्र प्रेरणादौ इति उच्यते। प्रेरणादौ आदिशब्दः तत्र कथितः अस्ति। आदिशब्देन के अर्थाः गृह्यन्ते इति चेत् हेतुहेतुमतो लिङ् इति सूत्रे हेतुहेतुमद्भावः इति कश्चन अर्थः उक्तः अस्ति। सोऽपि लिङ्लकारस्य अर्थः। प्रेरणादौ इत्यत्र आदिशब्देन हेतुहेतुमद्भावः अर्थः स्वीक्रियते। एवमेव आशिषि लिङ् लोटौ इति सूत्रे आशीरर्थे लिङ्लकारः लोट् लकारश्च भगवता पाणिनिना विहितः अस्ति। अतः तस्मिन् सूत्रे उक्तः आशीः इति अर्थः अपि लिङ्लकारस्य इति स्वीक्रियते। विद्यादयः अर्थाः पुनः हेतुहेतुमद्भावः अर्थः आशीः इति अर्थत्रयं लिङ्लकारस्य। तत्र आशीरर्थे यः लिङ्लकारः भवति तस्य प्रक्रिया अन्या भवति। विद्यादिषु अर्थेषु यः लिङ्लकारः भवति तस्य प्रक्रिया अन्या भवति। अतः तत्र आशीर्लिङ् विधिलिङ् इति अस्माभिः द्विविधानि रूपाणि तत्र अस्माभिः दृश्यते, अस्माकं कृते तत्र दृश्यते। अतः धातोः विधिलिङ्लकारे एकविधं रूपम्, आशीर्लिङ्लकारे अन्यविधं रूपम् अस्माकं कृते दृश्यते। तत्र हेतुहेतुमतोर्लिङ् इत्यनेन हेतुहेतुमद्भावे अर्थे लिङ्लकारः विधीयते। हेतुहेतुमद्भावः नाम कः इति चेत् हेतुः हेतुशब्दस्य कारणम् इत्यर्थः। हेतुहेतुमद्भावः हेतुः नाम कारणम्, हेतुमत् नाम कार्यम्। हेतुः अस्य अस्ति इति हेतुमत्। हेतुमत् नाम कार्यम्, हेतुः नाम कारणम्। तन्नाम यत्र द्वयोः क्रिययोः
परस्परं कार्यकारणभावः वर्तते स एव हेतुहेतुमद्भावः इति कथ्यते। यत्र द्वयोः क्रिययोः परस्परं कार्यकारणभावः उच्यते तादृशस्थले हेतुहेतुमद्भावः इति कथ्यते। हेतुहेतुमद्भावः अर्थः यदा गोचर्यते यदा दृश्यते तदानीं लिङ्लकारस्य प्रयोगः तत्र क्रियते। यथा अत्र किञ्चित् उदाहरणं ग्रन्थकारेण दत्तम्। यः ब्राह्मणाय अवगुरेत् तं शतेन यातयेत्। यो ब्राह्मणाय अवगुरेत् तं शतेन यातयेत् इति यथा। अस्मिन् वाक्ये द्वयोः क्रिययोः हेतुहेतुमद्भावः परस्परं कार्यकारणभावः दृश्यते। कः अर्थः? यः ब्राह्मणाय अवगुरेत्, अवगोरणं कन्नड भाषायां गुरायसदो इति उच्यते तदेव। अवगोरणं नाम चक्षोः विकासेन रोषप्रदर्शनम्। यदि कोपः आगच्छति चेत् चक्षुः एव कथयेत् अस्य कृते कोपः आगतः। यदा कोपः आगच्छति तदा चक्षुः कथं दृश्यते? स एव अवगोरणम् इति कथ्यते। चक्षोः विकासेन रोषप्रदर्शनम्। यः तादृश रोषप्रदर्शनं ब्राह्मणम् उद्दिश्य करोति, यः ब्राह्मणाय अवगुरेत्, ब्राह्मणं दृष्ट्वा तथा रोषप्रदर्शनं यदि करोति चेत् तर्हि तस्य शतरूप्यकाणि दण्डं, शतरूप्यकदण्डं देयं। सः शतेन यातयेत्। तस्य शतरूप्यकदण्डं देयम् अथवा शतसंवत्सर यातनं वा तस्य कर्तव्यं, शिक्षा देया इति धर्मशास्त्रे नियमः अस्ति। यः ब्राह्मणाय अवगुरेत् तं शतेन यातयेत्। अत्र पश्यन्तु, क्रियाद्वयमस्ति। यः ब्राह्मणाय अवगुरेत्, अवगोरणम् इति काचित् क्रिया, तं शतेन यातयेत्, यातनम् इति अपरा क्रिया। अवगोरणम् इति कारण हेतुः भवति। यदि सः ब्राह्मणाय अवगुरेत्, अवगोरणं करोति चेत् तर्हि तस्य सकाशात् 100 रूप्यकाणि स्वीकरणीयानि। सः तत्र दण्डः विधेयः। अतः यातनम् इति या क्रिया अस्ति सा क्रिया कार्यं भवति, हेतुमत् भवति। इत्थञ्च हेतुस्थले एका क्रिया, हेतुमत् स्थले अपरा क्रिया। यः ब्राह्मणाय अवगुरेत् तं शतेन यातयेत्। द्वयोः क्रिययोः, क्रिया नाम अत्र अवगोरणक्रिया, यातनक्रिया, अनयोर्मध्ये परस्परं कार्यकारणभावः दृश्यते, हेतुहेतुमद्भावः दृश्यते। अतः अत्र लिङ्लकारः प्रयुक्तः। अवगुरेत्, यातयेत् इत्यत्र लिङ्लकारः प्रयुक्तः अस्ति। इत्थञ्च यत्र यत्र हेतुमद्भावः दृश्यते, हेतुमद्भावः नाम द्वयोः क्रिययोः परस्परं कार्यकारणभावः दृश्यते, तत्रापि लिङ्लकारः भवति। केवलं प्रेरणादिषु अर्थेषु एव न, किन्तु हेतुहेतुमद्भावे अर्थेपि लिङ्लकारः भवति। एवमेव आशीरर्थे शुभं भूयात् इत्यादि वाक्येषु तत्र आशीर्वादः क्रियते। गुरुणा शिष्यस्य आशीर्वादः क्रियते शिष्याय। तादृशस्थलेपि लिङ्लकारस्य प्रसक्तिः भवति। शुभं भूयात् इत्थञ्च आशीरर्थः लिङ्लकारस्य अर्थः भवति। हेतुहेतुमद्भावः अपि लिङ्लकारस्य अर्थः भवति। इत्थञ्च विद्यादयः अर्थाः हेतुहेतुमद्भावः अर्थः आशीः इति तृतीयः अर्थः। एते अर्थाः लिङ्लकारस्य इति लिङ्लकार अर्थविमर्शः। लिङ्लकारस्य अर्थः एतावता समाप्तः। तर्हि अवशिष्टौ लकारौ कौ? अवशिष्टौ लकारो लुङ्लकारः, लृङ्लकारश्च। अत्र संशयाः सन्ति वा? हेतुहेतुमद्भावः पुनः आशीः, पुनः विद्यादयः अर्थाः निरूपिताः,
प्रवर्तनात्वम् अर्थं निरूपितं पुनः हेतुहेतुमद्भावः विवृतः आशिः इत्यर्थश्च विवृतः। अत्र संशयाः सन्ति वा? न महोदय। अस्तु, इतः परं लुङ् लकारस्य अर्थः। लुङर्थमाह भूतमात्रे इति भूतसामान्ये इत्यर्थः। तत्र भूतसामान्यं वर्तमानसामान्यं भविष्यत्सामान्यं। तत्र भूतसामान्ये लुङ् लकारः भवति। अनद्यतनभूतत्वम् अद्यतनभूतत्वम् इति अद्यतन अनद्यतन इति विशेषणं नास्ति, केवलं भूतसामान्यं। यत्र यत्र भूतकालः दृश्यते, भूतकालस्य प्रसक्तिः, तत्र सर्वत्रापि लुङ् लकारस्य प्रयोगः कर्तुं शक्यते। अद्यतने वा भवतु अनद्यतने वा भवतु। लुङ् लकार विधायकं सूत्रं किम् इति चेत् लुङ् इत्येव सूत्रम्। भूते इति अधिकृत्य लुङ् इति सूत्रात् लुङ् इति सूत्रेण लुङ् लकारः विधीयते भूतकालसामान्ये। तत्र लुङ् इति सूत्रं पाणिनीयं प्रमाणम्। अत्र विद्यमान ध्वंस प्रतियोगित्वं भूतत्वं। तर्हि भूतत्वं भूतकालसामान्ये लुङ् लकारः भवति इति उच्यते। तर्हि भूतत्वं नाम किं? भूतत्वस्य लक्षणं किं? यथा भवद्भिः वर्तमानत्वस्य लक्षणम् उक्तं, भविष्यत्वस्य लक्षणम् उक्तम्, एवमेव भूतत्वस्य किं लक्षणम् इति चेत् तत् लक्षणं ग्रन्थकारः कथयति। विद्यमान ध्वंस प्रतियोगित्वम्। तन्नाम तात्पर्यतः कः अर्थः? वर्तमानकालः एतावत् पर्यन्तम् आसीत्, वर्तमानकालः ध्वस्तः, तस्य नाशः जातः, सा क्रिया अवसिता। वर्तमानकालस्य समाप्तेः अनन्तरं यः कालः भवति स एव भूतकालः। वर्तमानकालः समाप्तः, क्रिया समाप्ता इति चेत् कः कालः? भूतकालः। इत्थञ्च वर्तमानकालस्य समाप्त्युत्तरं भूतकालः प्रारभ्यते। स एव ग्रन्थकारेण कथ्यते। विद्यमान ध्वंस प्रतियोगित्वं। विद्यमान, विद्यमान नाम उपस्थितस्य वर्तमानस्य यः ध्वंसः, एतावत्पर्यन्तं वर्तमानकालः आसीत्, इदानीं स च कालः ध्वस्तः, तस्य नाशः जातः। वर्तमानस्य यः प्रध्वंसः, तस्य प्रध्वंसस्य प्रतियोगी। कः प्रतियोगी? वर्तमानकालः यदा समाप्तः भवति तदानीं कः आगच्छति? तत्र भूतकालः आगत्य उपविशति। अतः तादृशध्वंसस्य प्रतियोगी भूतकालः। तत्त्वं प्रतियोगित्वं भूतत्वम्। इत्थञ्च वर्तमानस्य यः ध्वंसः प्रध्वंसः, तादृशप्रध्वंसस्य प्रतियोगी तन्नाम भूतकालः। स एव भूतकालः, प्रतियोगी एव भूतकालः। प्रतियोगित्वं भूतत्वं। तन्नाम वर्तमानकालः आसीत्, वर्तमानकालस्य समाप्त्युत्तरं भूतकालः प्रारभ्यते। यदा भूतकालः तदा किमिति वक्तव्यं? वर्तमानकालस्य ध्वंसः जातः। एतावत् पर्यन्तं वर्तमानकालः आसीत्, इदानीं सः ध्वस्तः। ध्वस्तश्चेत् तर्हि अग्रिमः भूतकालः तत्र आगत्य उपविशति, वर्तमानकालः तत्र समाप्तः भवति। अतः वर्तमानस्य प्रागभावः इति नोच्यते। यदि वर्तमानकाल एव नारब्धः तर्हि भविष्यत्कालस्य तत्र प्रसक्तिः। अतः वर्तमानस्य प्राक् अभावः इति नोच्यते, किन्तु वर्तमानकालस्य प्रध्वंसाभावः। घटः पूर्वम् आसीत्, सः ध्वस्तः, अतः तस्य प्रध्वंसाभावः। यथा
तद्वत् अत्रापि वर्तमानकालः पूर्वत्र आसीत् इदानीं स च वर्तमानकालः ध्वस्तः अतः वर्तमानकालस्य प्रध्वंसः जातः तादृश प्रध्वंसस्य प्रतियोगी प्रतियोगी नाम प्रकृते भूतकालः यस्य अभावः सः तस्य प्रतियोगी प्रतियोगी नाम भूतकालः तत्त्वं प्रतियोगित्वं भूतत्वम् इति भूतकालस्य भूतत्वस्य लक्षणं भवति ज्ञायते वा वर्तमान ध्वंस प्रतियोगित्वम् अत्र पदत्रयमस्ति वर्तमान ध्वंस प्रतियोगी वर्तमान नाम वर्तमान काल तस्य ध्वंसः नाशः तस्य प्रतियोगी तन्नाम भूतकाल यदा वर्तमानकालः ध्वस्तः भवति तदानीं कः तत्र आगच्छति भूतकालः तत्र आगच्छति अतः तस्य प्रतियोगी नाम भूतकालः प्रतियोगित्वं तत्र विद्यमानः धर्मः भूतत्वं तादृशभूतत्वे लुङ् लकारः भवति इति सूत्रस्य अर्थः ज्ञायते वा लक्षणं वर्तमान ध्वंस प्रतियोगित्वं भूतत्वं पुनः वक्तव्यं वा स्पष्टं महोदय स्पष्टं तत्र प्रतियोगित्वं भूतकाले अस्ति इति सत्यं सा प्रतियोगी भूतकाल एव तर्हि वर्तमानकालस्य ध्वंसस्य प्रतियोगित्वं भूतकाले अस्ति भूतकाल एव तत्र विद्यमानः धर्मः भूतत्वम् यस्य अभावः इति किं किं प्रतियोगित्वम् इत्यत्र यस्य तदेव प्रतियोगित्वं नाम तस्य अभावः वर्तमानकालस्य अभावः मीन्स् वाट् भूतकाल एव खलु अतः भूतकालः इति उच्यते अत्र प्रतियोगी नाम वर्तमानकालस्य अभावः सत्यं सः कः वर्तमानकालस्य अभावः मीन्स् कः भवति भूतकाल एव खलु अतः भूतकालः इति उच्यते यस्य अभावः सः तस्य प्रतियोगी प्रतियोगी नाम अभावः इति वयं जानीमः घटाभावः घटस्य प्रतियोगी अतः घटाभावः प्रतियोगी अत्रापि प्रतियोगी नाम वर्तमानकालाभावः सः कः वर्तमानकालाभावः भूतकालः अतः स एव प्रतियोगी तत्त्वं प्रतियोगित्वं तन्नाम भूतत्वं तादृशभूतत्वे लुङ् लकारः भवति पुनः तत्र संशयाः सन्ति वा अवगतम् इत्थञ्च अत्र विद्यमान ध्वंस प्रतियोगित्वं भूतत्वं तच्च नाम भूतत्वं तच्च क्रियायां निर्बाधम् इति विद्यमानेऽपि घटे घटः अभूत् इति प्रयोगः इदानीं भूतत्वम् इति यत् निरूपितं तच्च भूतत्वं कुत्र सम्भवति केवलं काले सम्भवति अथवा क्रियायां वा सम्भवति न तु पदार्थे घटः पटः इत्यादि पदार्थे भूतत्वं निरूपयितुं न शक्यते अत एव तादृशभूतत्वस्य क्रियायाम् उक्तत्वादेव भूतत्वं क्रियायामेव सम्भवति इति हेतोः विद्यमानेऽपि घटे घटः अभूत् इति प्रयोगः संगच्छते यदि भूतत्वं पदार्थे अन्वितं भवति भूतत्वस्य पदार्थे यदि अन्वयः क्रियते चेत् तर्हि घटः अभूत् इति वक्तुमेव न शक्यते पुरतः घटः दृश्यते तं पुरतः विद्यमानं घटं दृष्ट्वा घटः अभूत् इति वक्तुं शक्यते वा सुतरां न शक्यते घटः अभूत् भूतकालः तत्र कथं निरूपयितुं शक्यते घटः अधुनापि दृश्यते अतः किमुच्यते भूतत्वं न पदार्थे अन्वेति किन्तु क्रियायाम् अन्वेति घटे या वर्तमान क्रिया आसीत् तस्याः ध्वंसः जातः तादृश अतीतां क्रियां तादृशीम् अतीतां वर्तमान क्रियां मनसि निधाय अभूत् इति प्रयोगः अस्माभिः क्रियते
इत्थञ्च भूतत्वं वर्तमानत्वं भविष्यत्वम् इति ये धर्माः सन्ति ते सर्वेपि धर्माः क्रियायामेव अन्विताः भवन्ति न तु पदार्थेषु। यदि पदार्थे तेषाम् अन्वयः तर्हि घटः अभूत् इति पुरतः विद्यमानं पदार्थं दृष्ट्वा घटः अभूत् इति प्रयोक्तुमेव न शक्यते। इत्थञ्च भूतत्वस्य भविष्यत्वस्य वर्तमानत्वस्य वा न पदार्थे अन्वयः अपि तु क्रियायामेव। घटस्य या वर्तमानक्रिया आसीत् तस्याः ध्वंसः जातः इति तां क्रियां मनसि निधाय घटः अभूत् इति प्रयोगः अस्माभिः क्रियते। न तु घटरूपद्रव्यस्य नाशः अत्र जातः। घटरूपद्रव्यं तद्वदेव अस्ति, तस्य नाशः एतावत्पर्यन्तं नैव जातः। कस्याः नाशः जातः? केवलं क्रियायाः एव, वर्तमान क्रियायाः एव नाशः जातः। तद् मनसि निधाय घटः अभूत् इति प्रयोगः क्रियते। इत्थञ्च घटसत्त्वेपि घटः अभूत् इति भूतकारिकः प्रयोगः क्रियते। तत्र भूतत्वं तु क्रियायामेव अन्वितं भवति, न तु पदार्थे अथवा द्रव्ये। अतः एषः अंशः मनसि स्थापनीयः। भूतत्वं वा भवतु, भविष्यत्वं वा भवतु, वर्तमानत्वं वा भवतु, सर्वेपि धर्माः क्रियायामेव सम्भवन्ति, न तु पदार्थेषु। अतः घटः अभूत् इति प्रयोगः सङ्गच्छते। विद्यमान ध्वंस प्रतियोगी घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इति बोधः। घटः अभूत् इति वाक्यम् अस्ति, तस्य शाब्दबोधः कथं? शाब्दबोधः अधीतो वा? इदानीं भूषणसारे धात्वर्थप्रकरणे कथं शाब्दबोधः वक्तव्यः? तावत्पर्यन्तम् आगतं वा? कथं शाब्दबोधः वक्तव्यः इति? वर्तमानकालिक इदानीं फलं व्यापारः इति उक्तं, तयोः किं किं वर्तमानकालिक यावत्पर्यन्तम् आगतम्। नैव तत्र भूषणसारे अधीतो वा? इदानीं फलम् अस्ति, व्यापारः अस्ति, तयोः केन सम्बन्धेन अन्वयः? शाब्दबोधम् पुनः इदानीं न पठितम्। तिङ् चत्वारि, तस्य कुत्र अन्वयः केन सम्बन्धेन इति सर्वं नाधीतम्। अस्तु, आगमिष्यति। तत्र वाक्यार्थनिरूपणं कथम्? इदानीं धातोः अर्थद्वयं, तिङः अर्थचतुष्टयम् उक्तं। तत्र कः कुत्र सम्बध्नाति, केन सम्बन्धेन अन्वयं प्राप्नोति इति सर्वं यदि सम्बन्धानां विवरणं क्रियते चेत् तेन वाक्यार्थस्य निर्णयः जायते। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति उत्तरपादेन वाक्यार्थः निरूप्यते। वाक्यार्थः नाम शाब्दबोधः। कथम् एकस्य वाक्यस्य बोधः वक्तव्यः? शब्दात् जायमानः बोधः शाब्दबोधः। प्रकृते घटः अभूत् इति वाक्यम् अस्ति, अस्य शाब्दबोधः कथम् इति चेत् विद्यमान ध्वंस प्रतियोगी घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः। अत्र अभूत् इत्यत्र भूधातुः अस्ति, भूधातोः उत्पत्त्यनुकूलः व्यापारः अर्थः। तादृशव्यापारस्य आश्रयः घटः भवति, तदेव कथ्यते। घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः। अभूत् इत्यत्र भूधातुः अस्ति, तस्य उत्पत्त्यनुकूलः व्यापारः इत्यर्थः। सः व्यापारः कुत्र अस्ति? घटे अस्ति। अतः घटाभिन्नः, घटः व्यापारः इति अभिन्नः, तत्र भेदः नास्ति। घटाभिन्नः भिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः। परन्तु सः व्यापारः कीदृशः? विद्यमान ध्वंस प्रतियोगी, तन्नाम भूतकालिकः इत्यर्थः। तत्र उत्पत्त्यनुकूल व्यापारः, वर्तमानकालिकः उत्पत्त्यनुकूलः व्यापारः ध्वस्तः। इदानीं भूतकालिकः उत्पत्त्यनुकूलः व्यापारः तत्र विद्यमानः अस्ति।
विद्यमान ध्वंस प्रतियोगी अस्य कः अर्थः भूतकालिकः इत्यर्थः भूतकाल विशिष्टः घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इति बोधः भवति घटः अभूत् इति वाक्यस्य अभूत् इत्यत्र भूधातोः उत्पत्त्यनुकूल व्यापारः व्यापाराश्रयः कर्ता भवति अतः एषः व्यापारः प्रकृते कर्ता नाम घटः अतः एषः उत्पत्त्यनुकूल व्यापारः घटे अस्ति परन्तु सः व्यापारः किं विशिष्टः भूतकाल विशिष्टो वा वर्तमानकाल विशिष्टो वा भविष्यत्काल विशिष्टो वा इति चेत् सः व्यापारः भूतकालिकः भूतकाल विशिष्टः अस्ति तदेव कथ्यते विद्यमान ध्वंस प्रतियोगी भूतकाल विशिष्टः घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इत्येवं बोधः जायते सर्वत्रापि वाक्ये यत्र यत्र वाक्यं भवति तत्र सर्वत्रापि एतादृशः शाब्दबोधः वक्तुं शक्यते शाब्दबोधः कथं तत्र सर्वादौ अस्य अस्य च कः अर्थः इति ज्ञेयः इदानीं भवद्भिः एतावत्पर्यन्तं धातोः अर्थः कः इत्येव दृष्टः तस्य अर्थस्य कुत्र समन्वयः कर्तव्यः इदानीं व्यापारस्य कर्तरि अन्वयः केन सम्बन्धेन फलस्य व्यापारे अन्वयः केन सम्बन्धेन इति यदा निरूप्यते तदानीं शाब्दबोधस्य अवगमनं भवति इदानीं शाब्दबोधं पश्यन्तु स्पष्टप्रतिपत्तिः पुनः धात्वर्थप्रकरणे भविष्यति इत्थञ्च घटः अभूत् इत्यस्य अत्र उक्तवती शाब्दबोधे अत्र घटः अभूत् इत्यत्र एकत्वसंख्या विशिष्ट नाशानुकूलव्यापारः तदपि इति न भवति वा नाशानुकूलः नश्यति इत्यत्र नाशानुकूलव्यापारः इति भवति अत्र नश्यति इत्यत्र नाशानुकूलः व्यापारः अत्र तु अभूत् इति अस्ति खलु नाशः न अस्य केवलं वर्तमानस्य नाशः न तु व्यापारस्य वर्तमानकालिकः यः व्यापारः तस्य नाशः अतः नाशानुकूलः इति नोच्यते यदि घटः नश्यति इति अस्ति चेत् तर्हि नाशानुकूलः इति वक्तव्यम् अत्र घटः अभूत् इति अस्ति खलु अतः उत्पत्त्यनुकूलः व्यापारः इत्येव कथ्यते व्युत्पत्त्यनुकूलव्यापारः भूतकालिक इति वक्तुं शक्यते वा नो चेत् भूतकालिकः सत्यं भूतकालिकः उत्पत्त्यनुकूलः व्यापारः इत्येव वक्तव्यम् एवं पुनः एकत्वसंख्या इत्यादिकं सर्वं अत्र विद्यमानध्वंसप्रतियोगी एकत्वसंख्या विशिष्ट घटाभिन्नाश्रयकः उत्पत्त्यनुकूलव्यापारः इतोपि सुदीर्घः कार्यकारणभावः अत्र वक्तुं शक्यते किञ्चित् शार्ट् कथितं ग्रन्थकारेण यतोहि घटः इत्यत्र एकत्वसंख्या अस्ति अतः एकत्वसंख्या विशिष्टः घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इति सुदीर्घः शाब्दबोधः अत्र वक्तुं शक्यते पुनः भूतकालिका इति नावश्यकं वा नास्ति भूतकालिकः इत्यस्यैव विद्यमानध्वंसप्रतियोगी इत्यर्थः विद्यमानध्वंसप्रतियोगी इस् इक्वल् टु भूतकालिकः तदपि तस्मिन् स्थाने भूतकालिकः इति वक्तुं शक्नुमः वा वक्तुं शक्यते यदि परीक्षायां स्मरणं नागतं चेत् विद्यमानध्वंसप्रतियोगी इति स्मरणं नागतं चेत् भूतकालिकः भूतकालविशिष्टः इति वक्तुं शक्यते चिन्ता नास्ति स एव अर्थस्तु समान एव अतः भूतकालविशिष्टः घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इति वा वक्तुं शक्यते चिन्ता नास्ति इत्थञ्च विद्यमानध्वंसप्रतियोगी घटाभिन्नाश्रयकः उत्पत्त्यनुकूलः व्यापारः इति बोधः इदानीं सर्वेषामपि कालः एतावत्पर्यन्तं निरूपितः अद्यतनः अनद्यतनः भूतकालः भविष्यत्कालः इति सर्वम् अस्माभिः निरूपितं तस्य संक्षेपेण पुनः स्मारणं करोति ग्रन्थकारः एतावत्पर्यन्तम् अस्माभिः यद्यत् अधीतं तस्य पुनः स्मारणं ग्रन्थकारेण क्रियते
कथम् अयमत्र संग्रहः एतावत् पर्यन्तं ये अंशाः उक्ताः बहु अस्माभिः सर्वेषामपि संग्रहः अत्र क्रियते कालः द्विविधः वयं जानीमः एव कालः द्विविधः अद्यतनः अनद्यतनश्च तथा हि कालः द्विविधः भवति अद्यतनः अनद्यतनश्च आद्यः त्रिविधः तत्र अद्यतनः त्रिविधः भवति भूत भविष्यत् वर्तमान भेद बहु पूर्वम् अस्माभिः दर्शितं स्मरन्ति वा एकं स्क्रीन् शेर् कृत्वा तत्र भेदाः दर्शिताः आसन् तदेव कथयति ग्रन्थकारः कुत्र अस्ति अत्र अस्ति पश्यन्तु कालः द्विविधः भवति अद्यतनः पुनः अनद्यतनश्चेति अद्यतनः त्रिविधः भूतः वर्तमानः पुनः भविष्यत् अन्त्यः द्विविधः अनद्यतनोऽपि द्विविधः भवति भूतानद्यतनः भविष्य अनद्यतनः तत्र वर्तमानत्वे लट् वर्तमान सामान्ये लट् लकारः भवति भूतत्वमात्रे लुङ् भूतकाल सामान्ये लुङ् लकारः भवति भविष्यत्ता मात्रे लृट् लकारः भविष्यत् सामान्ये अर्थे लृट् लकारः भवति वर्तमाने लट् भूते लुङ् भविष्यदर्थे लृट् लकारः भवति हेतु हेतु मद्भावादि अधिकार्थ विवक्षाया अनयोः लृङ् हेतु हेतु मद्भावः अर्थः पुनः भूतार्थः भविष्यदर्थः इति यदा अर्थत्रयं भवति चेत् तर्हि तदानीं लृङ् लकारः तत्र प्रयुज्यते लृङ् लकारस्य विवरणं पुनः ग्रन्थकारेण क्रियते हेतु हेतु मद्भावः भूतकालः एवं भविष्यत्कालः यदा भवति तदानीं लृङ् लकारस्य प्रसक्तिः तत्र भविष्यति अनद्यतने भूतत्वेन विवक्षिते लङ् लकारः अनद्यतनत्वं भूतत्वं यदा भवति चेत् तर्हि तादृशस्थले लङ् लकारस्य प्रसक्तिः तत्रैव परोक्ष विवक्षायां लिट् लकारः अनद्यतनत्वं प्लस् भूतत्वं प्लस् परोक्षत्वम् इति अर्थः यदा विवक्षते तदानीं लिट् लकारस्य प्रयोगः क्रियते तादृशे भविष्यति लुट् लकारस्य प्रयोगः तादृशे नाम अनद्यतन तादृश अनद्यतन भविष्यदर्थे लुट् लकारस्य प्रसक्तिः भवति इत्येवं सर्वेषामपि लकाराणां सारसंग्रहः अत्र कृतः लिङ् लकारस्य विषये तु उक्तमेव अद्यतन अनद्यतन इत्यनयोर्मध्ये एते भेदाः सन्ति तत्र प्रमुखः द्विविधः अद्यतनः अनद्यतनः अद्यतनः इत्यत्र विभागत्रयः भूतः वर्तमानः भविष्यत् अनद्यतनः इत्यत्र विभागद्वयः भूतः भविष्यत् तत्र केवल अनद्यतनभूते लङ् लकारः अनद्यतन भूत प्लस् परोक्ष तदानीं लिट् लकारः भूतसामान्ये लुङ् वर्तमानसामान्ये लट् भविष्यत् सामान्ये लृट् अनद्यतन भविष्यति लुट् लकारः हेतु हेतु मद्भावः प्लस् भूतकालं प्लस् भविष्यत् कालः यदा भवति तदानीं लृङ् लकारस्य प्रसक्तिः विद्यादिषु अर्थेषु लिङ् लकारस्य प्रसक्तिः इत्येवं सर्वेषामपि लकाराणाम् अर्थनिर्देशः अत्र कृतः इतः परम् एक एव लकारः अवशिष्टः लृङ् लकारः लृङ्-अर्थमाह समयः जातो वा पुनः कक्षा अस्ति वा इदानीं कक्षा अस्ति वा नास्ति महोदय नास्ति उक्त्वा समापयामः वा तदानीं लकारार्थप्रकरणं एक लघु संशयः अस्ति वद भट्टिकाव्यमस्ति खलु तत्र तु लुङ् लकारस्य एव अधिकः उपयोगः जातः तत्तु परोक्षे खलु तत्र तु लिट् लकारस्य उपयोगः करणीयः आसीत् खलु कुत्र कुत्र नैव लुङ् लकारः कर्तुं शक्यते यतोहि लुङ् लकारस्य नियमः अस्माभिः कोऽपि नोक्तः खलु भूतसामान्ये इति उक्तः अतः यत्र यत्र
लिटः प्रसक्तिः अस्ति तत्र लुङः प्रयोगः कर्तुं शक्यते परन्तु यत्र यत्र लुङ् तत्र तत्र लिट् इति वक्तुं न शक्यते यत्र यत्र लिट् तत्र तत्र लुङ् कर्तुं शक्यते परन्तु उल्टा कर्तुं न शक्यते यत्र यत्र लुङ् तत्र तत्र लिट् कर्तुं न शक्यते यतोहि तत्र भूतसामान्य इति उक्तं खलु अतः एतद् क्षणं यावत् पूर्वत्र परोक्षे भवतु न भवतु तत्र उपयोगं कर्तुं शक्यते लुङ्लकारस्य लुङ्लकारस्य परोक्षत्वम् अपरोक्षत्वम् इति किमपि नास्ति परोक्षत्वम् अपरोक्षत्वम् अद्यतनत्वम् अनद्यतनत्वम् इति किमपि नास्ति यदि भूतत्वं तर्हि लुङ् कर्तुं शक्यते अतः लिटः विषये लुङः प्रसक्तिस्तु अस्ति एतत् क्षणं विहाय इदानीं सार्ध एकघण्टा वा इतः पूर्वं सर्वत्रापि लुङ्लकारस्य प्रसक्तिः भवत्येव 130 नाम 125 आरभ्य पूर्वत्र यद्यद् जातं यानि यानि कार्याणि जाता तत्र सर्वत्रापि अभूत् इति वक्तुं शक्यते एव तत्र निर्बन्धः नास्ति अतः प्रायः बाहुल्येन लुङ्लकारस्यैव प्रयोगाः दृश्यन्ते केवलं भट्टिकाव्ये इत्येव न प्रायः सर्वत्र लुङ्लकारस्यैव प्रयोगाः दृश्यन्ते क्वचित् लिट्लकारस्यापि प्रयोगाः कविभिः क्रियन्ते अतः तत्र अर्थः द्रष्टव्यः यत्र लिट् अस्ति तत्र अर्थः सम्यक् ज्ञेयः यत्र लुङ् अस्ति चेत् तत्र अर्थपरिशीलनम् अनपेक्षितमेव यदि भूतत्वं तर्हि लुङ् भवत्येव सः समीचीन एव प्रयोगः भवति अन्यथा शुक्रवासरे कक्षा अस्ति खलु तदा किञ्चिदस्ति तदा उक्त्वा समापयामः पुनः अहं क्वश्चन् बेङ्क् अपि दास्यामि परीक्षानिमित्तं क्वश्चन् बेङ्क् अपि दास्यामि तत्र मया तु निर्मिताः 2 मार्क्स् क्वश्चन् यथा तत्र क्वश्चन् पेपर् मध्ये भवति तद्वदेव प्रश्नाः निर्मिताः तत्र 2 मार्क्स् अङ्कानां प्रश्नाः पुनः 5 अङ्कात्मकाः प्रश्नाः 10 and 15 अङ्कानां प्रश्नाः सन्ति तत्र 15 अङ्कानां ये प्रश्नाः सन्ति तेषां भवद्भिः उत्तरं लेखनीयम् असैन्मेण्ट् रूपेण ज्ञायते वा अन्येषां तु उत्तरं विलिख्य प्रेषयन्तु इति न वदामि अन्येषाम् उत्तरं भवद्भिः लिखितं चेत् एग्जाम् मध्ये अनुकूलं भवति परन्तु तत्र 15 मार्क्स् प्रति ये प्रश्नाः सन्ति तेषां प्रश्नानाम् उत्तरं विलिख्य मम कृते प्रेषणीयम् इंटर्नल मार्क्स् दातुं सर्वाणि अपि लेखनीयानि वा तत्र 5 वा 6 वा सन्ति तावत् तर्हि सर्वमपि लेखनीयं 6 वा 5 वा सन्ति 5 प्रश्नानाम् उत्तरं लेखनीयम् अस्तु विलिख्य प्रेषणीयं मया अहं मेल ID दास्यामि तत्र प्रेषय हस्तेन वा टैप् कृत्वा वा तद् कथञ्चित् भवताम् आनुकूल्यं हस्तेन लिखन्ति वा टैप् कुर्वन्ति प्रेजेन्टेशन् किमपि न भवति किल किं प्रेजेन्टेशन् रूपेण किमपि सेमिनार् करणीयमासीत् परन्तु अधुना समयः एव नास्ति खलु सेमिनार् तु अन्येषां कृतं भवतां कृते विलम्बेन आरब्धम् इतोपि ईषदेव पाठितं तत्र सर्वे कथं सेमिनार् करिष्यन्ति विषयः अल्पः अस्ति अतः सेमिनार् अस्मिन् पर्याये मास्तु आगामि पर्याये तु अवश्यं कार्यम् यतोहि अस्माकं विलम्बेन आरब्धं खलु बहु नैव पाठितम् अस्माकं भवतां च किं विचारविनिमयः अधिकतया नैव जात एव अतः अस्मिन् पर्याये कथञ्चित् कुर्मः आगामिपर्याये सेमिनार् अपि कार्यम् अत्र केवलम् असैन्मेण्ट् लिखन्तु तदर्थमेव अङ्काः दीयन्ते किञ्चित् शीघ्रं प्रेषयति चेत् किञ्चित् शीघ्रं प्रेषयति चेत् शीघ्रं प्रेषय पाठः समापनीयः शुक्रवासरे समाप्य अद्य समाप्तं चेत् अद्यैव दास्यामि स्म शुक्रवासरे कुर्मः शुक्रवासरे एव ददामि कदा प्रेषणीयः महोदय मम कृते वा 12th दिनाङ्कात् प्राक् यतोहि अस्माभिः 15 दिनाङ्कात् प्राक् इंटर्नल मार्क् दे अतः तावदभ्यन्तरे भवद्भिः दे अनन्तरं मिलति चेत् अङ्काः नैव मिलन्ति यतोहि तद् इंटर्नल मार्क् दद्मः चेदेव UCMS हाल् टिकेट् दास्यति अन्यथा हाल् टिकेट् एव न दास्यति अतः तावत् अभ्यन्तरे युष्माभिः दे दत्तं चेत् इंटर्नल मार्क् दीयन्ते मिलन्ति
अस्तु यदि लिखन्ति चेत् अद्यैव प्रेषयामि। पाठः ईषद् अवशिष्टः, चिन्ता नास्ति, अद्यैव प्रेषयामि, अद्यैव उपविश्य लिखतु। शिवानी महोदयेन उक्तं पूर्वस्मिन् कक्षायां किञ्चित् धात्वर्थमपि भवती पाठयति वा इति। अहं वा? आम्, केन उक्तं? शिवानी महोदयेन उक्तम्। अहं न जानामि खलु। अत्र केवलं प्रथमकारिकायाः एव वयं स्मः, अतः सा भवती पृच्छति she will ask you मम तु लकारार्थप्रकरणं दत्तं कृतं, प्रश्नपत्रिका निर्मिता च, अनन्तरं तद् पश्यामि, तद् यदि कर्तव्यं चेत् अनन्तरं करोमि। अस्तु, पुनः 15 अभ्यन्तरे सर्वं समापनीयं खलु, अतः किन्तु इदानीं युष्माकं सीनियर्स् ये सन्ति तेषां धात्वर्थप्रकरणं तत्र किञ्चित् पाठ्यं, लकारार्थप्रकरणं नैव स्पृष्टमासीत्। इदानीं सावाभिः शिवानी मेडमपि पाठयति, अहमपि पाठयामि, अतः अधिकमेव जातं युष्माकं। तत्र धात्वर्थप्रकरणे स्वल्पम् अधीतं चेदपि लकारार्थप्रकरणं सम्पूर्णं दृष्टं। तेषां कृते एव लकारार्थप्रकरणं नैव पाठितम्, ईषदपि नैव पाठितम्। अतः चिन्ता नास्ति, एग्जाम् तु कर्तुं शक्यते, यदि अपेक्षितं चेत् तत्र कारिकाद्वयं पाठयामि। तत्र मध्ये मध्ये कर्तुं न शक्यते, तद् एकस्मात् अन्यस्य लिङ्क् वर्तते। इदानीं धात्वर्थप्रकरणेपि मध्ये मध्ये पाठयामि इति कर्तुं न शक्यते। अस्तु, यदि तथा अस्ति चेत् तत्र सकर्मक अकर्मक लक्षणविषये अस्ति, मेडम् यदि वदति चेत् पुनः पाठयामि। पुनः शुक्रवासरे तु इदं समाप्तं, लकारार्थप्रकरणं समाप्तं। अस्तु, तर्हि इदानीमेव प्रेषयामि, असैन्मेण्ट् अद्यारभ्य एव उपविश्य लिखतु। धन्यवादः। धन्यवादः। पुनः संस्कृते